अस्य श्री सुब्रह्मण्य सहस्रनाम स्तोत्रमाला मंत्रस्य ब्रह्मा ऋषिः अनुष्ठुप् छन्दः श्री सुब्रह्मण्यो देवता शरजन्माक्षय इति बीजम् शक्तिधरोक्षय कार्तिकेय इति शक्तिः क्रौंचधर इति कीलकम् शिखिवाहन इति कवचम् षण्मुखाय इति ध्यानम् ध्यायेत् षण्मुखमिन्दुकोटिसदृशं रत्नप्रभाशोभितं बालार्कद्युतिषट्किरीटविलसत्केयूरहारान्वितं कर्णालम्बितकुण्डलप्रविलसद्गण्डस्थलाशोभितं किञ्चित्कङ्कणकिङ्किणीरवयुतं शृङ्गारसारोदयम् ध्याये दीप्सितसिद्धिदं शिवसुतं श्रीद्वादशाक्षं गुहं खेटं कुक्कुटमंकुशं च वरदं पाशं धनुश्चक्रकं वज्रं शक्तिमसिं च शूलमभयं दोर्भिर्धृतं षण्मुखं ध्याये चित्रमयूरवाहनशुभं चित्रांबरालंकृतम् इति ध्यानम् अथ सहस्रनामस्तोत्रप्रारम्भः अचिन्त्यशक्तिरनघस्त्वक्षोभ्यो ह्यपराजितः अनाथवत्सलो मोघस्त्वशोकोऽप्यजरो भयः अत्युदारो ह्यगहरस्त्वग्रगण्यो ग्रिजासुतः अनन्तमहिमापारो अनन्तसौख्यप्रदो व्ययः अनुत्तमोक्षयो नादिरप्रमेयोऽक्षरोच्युतः अकल्मषोऽभिरामोऽग्रद्धुर्यश्चामितविक्रमः अतुलस्त्वमृतो घोरस्त्वनन्तोऽनन्तविक्रमः अनाथनाथो ह्यमलो अप्रमत्तोऽमरप्रभुः अरिन्दमोऽखिलाधारस्त्वणिमादिगुणाग्रणीः अचञ्चलोमरस्तुत्यो ह्यकलङ्को अमिताशनः अग्निभूरनवन्द्याङ्गो अद्भुतो भीष्टदायकः अतीन्द्रियो ह्यमेयात्मा अदृश्यो व्यक्तलक्षणः आपद्विनाशकस्त्वार्यस्त्वाढ्यस्त्वागमसंस्तुतः आर्तसंरक्षणस्त्वाद्यस्त्वानन्दस्त्वार्यसेवितः आश्रितेष्टार्थवरदो अनन्तार्थफलप्रदः आश्चर्यरूपस्त्वानन्द आपन्नार्तिविनाशनः इभवक्त्रानुजस्त्विष्टः इभासुरहरात्मजः इतिहासश्रुतिस्तुत्य इन्द्रभोगफलप्रदः इष्टापूर्तिफलप्राप्तिरिष्टेष्टवरदायकः इहामुत्रेष्टफलदस्त्विष्टदस्त्विन्द्रवन्दितः ईडनीयस्त्वीशपुत्र ईप्सितार्थप्रदायकः ईतिभीतिहरश्चेड्य ईषणत्रयवर्जितः उदारकीर्तिरुद्योगी चोत्कृष्टोरुपराक्रमः उत्कृष्टशक्तिरुत्साही उदारश्चोत्सवप्रियः उज्जृम्भवुद्भवश्चोग्र उदग्रश्चोग्रलोचनः उन्मत्तश्चोष्णशमन उद्वेगघ्नोरगेश्वरः उरुप्रभावश्चोदीर्णः उमासूनुरुदारधीः
ऊर्ध्वरेतस्तुतस्तूर्ध्वगतिदस्तूर्विपालकः ऊर्जितस्तूर्ध्वगस्तूर्ध्ववूर्ध्वलोकैकनायकः ऊर्जवानूर्जितोदारस्तूर्जितोर्जितशासनः ऋषिदेवगणस्तुत्य ऋणत्रयविमोचनः ऋजुरूपो ऋजुकरो ऋजुमार्गप्रदर्शनः ऋतम्भरो ऋजुप्रीतो ऋषभस्तृद्धिदोषिचः ऋळोतोद्धारकोऽलृतभवपाशप्रभञ्जनः एणाङ्कधरसत्पुत्रस्त्वेक एनः प्रणाशनः ऐश्वर्यदश्चैन्द्रभोगी जैदीहश्चैन्द्रवद्युतिः ओजस्वी औषधीस्थानश्चोजोदश्चोदनप्रियः औदार्यशीलस्त्वौपमेय औग्रस्त्वौन्नत्यदायकः औदार्यस्त्वौषधाकार औषधिस्त्वौषधधारकः अंशुमाल्यंशुमालाढ्य अम्बिकातनयोन्नदः अन्धकारि सुतोऽन्धत्वहारी अम्बुजलोचनः अस्तमायोमराधीशो अस्पष्टोऽस्तोकपुण्यदः अस्तामित्रोऽस्तरूपश्च स्खलत्सुगतिदायकः कार्तिकेयः कामरूपः कुमारः क्रौञ्चधारणः कामदः कारणः काम्यः कमनीयः कृपाकरः काञ्चनावः कान्तियुक्तः कामी कामः प्रदः कविः कीर्तिकृत्कुक्कुटधरः कूटस्थकुवलेक्षणः कुङ्कुमाङ्कः कमहरः कुशलः कुक्कुटध्वजः कृशानुसम्भवः क्रूरः क्रूरघ्नः कलितापहृत् कामरूपः कल्पतरुः कान्तः कल्पितदायकः कल्याणकृत्क्लेशनाशः कृपालुः करुणाकरः कलुषघ्नः क्रियाशक्तिः कठोरः कवचीकृतिः कोमलाङ्गः कुहू प्रीतः कुत्सितघ्नः कलाधरः ख्यातः खेटधरः खड्गी खट्वाङ्गी खलनिग्रहः ख्यातिप्रदः खेचरेशः ख्यातेहः खेचरस्तुतः खरतापहरः खस्तः खेचरः खेचराश्रयः खण्डेन्दुमौळितनयः खेलाखेचरपालकः खस्तप्रियः खण्डितागः खेचरीजनपूजितः गाङ्गेयो गिरिजापुत्रो गणनाथानुजो गुहः गोप्ता गीर्वाणसंसेव्यो गुणातीतो गुहाश्रयः गतिप्रदो गुणनिधिर्गम्भीरो गिरिजात्मजः गूढरूपो गदहरः गुणाधीशो गुणाग्रणीः गोधरो गहनो गुप्तो गर्वघ्नो गुणवर्धनः गुह्यो गुणज्ञो गीतज्ञो गतातङ्को गुणाश्रयः गद्यपद्यप्रियो गुण्यो गोस्तुतो गगनेचरः गणनीयचरित्रश्च गतक्लेशो गुणार्णवः घूर्णिताक्षो घृणनिधिर्घनगम्भीरघोषणः घण्टानादप्रियो घोराघौघनाशो घनप्रियः घनानन्दो घर्महन्ता घृणिमान् घृष्टिपातकः घृणी घृणाकरो घोषो घोरदैत्यापहारकः घटितैश्वर्यसंगोहो घनार्थी घनविक्रमः चित्रकृच्चित्रवर्णश्च चञ्चलश्चामरद्युतिः चिन्मयश्चित्स्वरूपश्च चिदानन्दश्चिरन्तनः
चित्रचेलश्चित्रतरश्चिन्तनीय च मकृतिः चोरघ्नश्चतुरश्चारु चामीकर विभूषणः चन्द्रार्ककोटिसदृशश्चन्द्रमौळितनूभवः छादिताङ्कश्चद्महन्ता छेदिताखिलपातकः छटीकृतमहाक्लेशः क्षत्रीकृतमहायशाः छेदिताशेषसन्तापश्चरितामृतसागरः छन्नत्रैगुण्यरूपश्च छिन्नैनाश्छिन्नसंशयः छन्दोमयश्छन्दगामी छिन्नपाशश्छविच्छदः जगद्भितो जगत्पूज्यो जगज्येष्ठो जगन्मयः जनको जाह्नवी सूनुर्जिता मित्रो जगद्गुरुः जयी जितेन्द्रियो जेत्रा जरामरणवर्जितः ज्योतिर्मयो जगन्नाथो जगज्जीवो जनाश्रयः जगत्सेव्यो जगत्कर्ता जगत्साक्षी जगत्प्रियः जम्भारिवन्द्यो जयदो जगज्जनमनोहरः जगदानन्दजनको जनजाढ्यापहारकः जपाकुसुमसङ्काशो जनलोचनशोभनः जनेश्वरो जगद्व्याप्तो जनजन्मनिबर्हणः जयदो जन्तुतापघ्नो जितदैत्यमहाव्रजः जितामायोजितक्रोधो जितदम्भो जनप्रियः झञ्झानिलमहावेगो झटिताशेषपातकः झर्झरीकृतदैत्यौघो झल्लरीवाद्यसुप्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः टङ्कारनृत्यविभवष्टङ्कवज्रध्वजाङ्कितः टङ्किताखिललोकश्च टङ्कितैनस्तमो रविः डम्बरप्रभवो डम्भो डम्भाडमरुकप्रियः डमरोत्कटसन्नादो डमरोत्कटजाण्डजः ढक्कानादप्रियकरो ढळितारवसङ्कुलः ढाकितामरसन्दोहो ढुण्डि विघ्नेश्वरानुजः तत्त्वज्ञस्तत्त्वगस्तीव्रस्तपोरूपस्तपोमयः त्रयीमयस्त्रिकालज्ञस्त्रिमूर्तिस्त्रिगुणात्मकः त्रिदशेषस्तारकारिस्तापघ्नस्तापसप्रियः तुष्टिदस्तुष्टिकृत्तीक्ष्णः तपोरूपस्त्रिकालवित् स्तोतास्तव्यस्तवप्रीतः स्तुतिस्तोत्रस्तुतप्रियः स्थितस्थायीस्थापकश्च स्थूलसूक्ष्मप्रदर्शकः स्थविष्ठस्थविरः स्थूलः स्थानदस्थैर्यदस्थिरः दान्तोदयापरोदाता दुरितघ्नो दुरासदः दर्शनीयो दयासारो देवदेवोदयानिधिः दुराधर्षो दुर्विगाह्यो दक्षो दर्पणशोभितः दुर्धरो दानशीलश्च द्वादशाक्षो द्विषड्भुजः द्विषट्कर्णो द्विषट्बाहुर्दीनसन्तापनाशनः दन्तशूकेश्वरो देवो दिव्यो दिव्याकृतिर्दमः दीर्घवृत्तो दीर्घबाहुर्दीर्घदृष्टिर्दिवस्पतिः दण्डोदमयिता दर्पो देवसिंहो दृढव्रतः दुर्लभो दुर्गमो दीप्तो दुष्प्रेक्षो दिव्यमण्डनः दुरोदरघ्नो दुःखघ्नो दुरारिघ्नो दिशाम्पतिः दुर्जयो देवसेनेशो दुर्ज्ञेयो दुरतिक्रमः
दंभो दृप्तो देवऋषिर्दैवज्ञो दैवचिन्तकः। धरो धर्मपरो धनदो धृतिवर्धनः धर्मेशो धर्मशास्त्रज्ञो धन्वी धर्मपरायणः धनाध्यक्षो धनपतिर्धृतिमान् धृतकिल्बिषः धर्महेतुर्धर्मशूरो धर्मकृद्धर्मविद्रुमः धाता धीमान् धर्मचारी धन्यो धुर्यो धृतव्रतः नित्योत्सवो नित्यतृप्तो निर्लेपो निश्चलात्मकः निरवध्यो निराधारो निष्कलंको निरंजनः निर्ममो निरहंकारो निर्मोहो निरुपद्रवः नित्यानन्दो निरातंको निष्प्रपंचो निरामयः निरवध्यो निरीहश्च निर्द्वन्द्वो निर्मलात्मकः नित्यानन्दो निर्जरेशो निस्संगो निगमस्कुतः निष्कलंको निरालंबो निष्प्रत्यूहो निजोद्भवः नित्यो नित्यैककल्याणो निर्विकल्पो निराश्रयः नेता निधिर्नैकरूपो निराकारो नदीसुतः पुलिन्दकन्या रमणो पुरजित् परमप्रियः प्रत्यक्षमूर्ति प्रत्यक्षः परेशः पूर्णपुण्यदः पुण्यकरो पुण्यरूपो पुण्यः पुण्यपरायणः पुण्योदयः परञ्ज्योतिः पुण्यकृत् पुण्यवर्धनः परानन्दः परात्परः पुण्यकीर्तिः पुरातनः प्रसन्नरूपः पाण्ड्येशः पन्नगः पापनाशनः। प्रणतार्तिहरः पूर्णः पार्वतीनन्दनः प्रभुः पूतात्मा पुरुषः प्राणः प्रभवः पुरुषोत्तमः प्रसन्नः परमस्पष्टः परः परिवृढः परः परमात्मा परब्रह्मा परार्थप्रियदर्शनः पवित्रः पुष्टितः पूतिः पिङ्गलः पुष्टिवर्धनः पापहारी पाशधरः प्रमत्तासुरशिक्षकः पावनः पावकः पूज्यः पूर्णानन्दः परात्परः पुष्कलः प्रवरः पूर्वः पितृभक्तः पुरोगमः परब्रह्मस्वरूपश्च परमैश्वर्यकारणः प्राणदः प्राणजनकः प्रतिष्ठः पावकोद्भवः परार्थदः पुष्टिकरः प्रकाशात्मा प्रतापवान् प्रज्ञापरः प्रतिष्ठार्थो पृथुः पृथुपराक्रमः फणीश्वरः फणिवरः फणामणिविभूषणः फलदः फलहस्तश्च पुल्लाम्बुसुविलोचनः फट्फट्फाटितपापौघः फणिराजविभूषणः बाहुलेयो ब्रह्मरूपो बलिष्ठो बलवान् बली ब्रह्मेश विष्णुरूपश्च बुद्धो बुद्धिमताम्बरः बालरूपो बृहद्गर्भो ब्रह्मचारी बुधप्रियः बहुश्रुतो बहुमतिः ब्रह्मण्यो ब्राह्मणप्रियः बलप्रमथनो ब्रह्मा बहुरूपो बहुप्रदः।
बृहद्भानुतनुभूतो बृहत्सेनो विलेशयः बहुबाहुबलः श्रीमान् बहुदैत्यविनाशकः बिलद्वारान्तराणस्थो बृहच्छक्तिधनुर्धरः बालार्कद्युतिमान् बालो बृहद्वक्षा बृहत्तमः भव्यो भोगीश्वरो भाव्यो भावनाशो भवप्रियः भक्तिगम्यो भवहरो भावज्ञो भक्तसुप्रियः भुक्तिमुक्तिप्रदो भोगी भगवान् भाग्यवर्धनः भ्राजिष्णुर्भावनो भर्ता भीमो भीमपराक्रमः भूतितो भूतिकृद्भोक्ता भूतात्मा भुवनेश्वरः भावको भद्रकृद्भूष्टुर्भावकेष्णो भवोद्भवः भवतापप्रशमनो भोगवान् भूतभावनः भोज्यप्रदो भ्रान्तिनाशो भानुमान् भुवनाश्रयः भूरिभोगप्रदो भद्रो भजनीयोऽभिषक्पतिः महासेनो महोदारो महाशक्तिर्महाद्युतिः महाबुद्धिर्महावीर्यो महोत्साहो महाबलः महाभोगी महामायी मेधावी मेखली महान् मुनिस्तुतो महामान्यो महानन्दो महायशाः महोर्जितो माननिधिर्मनोरथफलप्रदः महोदयो महापुण्यो महाबलपराक्रमः मानदो मतिदो मानी मुक्ता माला विभूषणः मनोहरो महामुख्यो महर्तिमूर्तिमान् मुनिः महोत्तमो महोपायो मोक्षदो मङ्गलप्रदः मुदाकरो मुक्तिदाता महाभोगो महोरगः यशस्करो योगयो निर्योगिष्ठो यमिनां वरः यशस्वी योगपुरुषो योग्यो योगनिधिर्यमी यतिसेव्यो योगयुक्तो योगविद्योगसिद्धिदः यन्त्रो यन्त्री च यन्त्रज्ञो यन्त्रवान् यन्त्रवाहकः यातनारहितो योगी योगीशो योगिनां वरः रमणीयो रम्यरूपो रसज्ञो रसभावकः रञ्जनो रञ्जितो रागिणे रुचिरो रुद्रसम्भवः रणप्रियो रणोदारो रागद्वेषविनाशनः रत्नार्चिरुचिरो रम्यो रूपलावण्यविग्रहः रत्नाङ्गदधरो रत्नभूषणो रमणीयकः रुचिकृद्रोचमानश्च रञ्जितो रोगनाशनः राजीवाक्षो राजराजो रत्नमाल्यानुलेपनः ऋग्यजस्सामसंस्तुत्यो रजसत्त्वगुणान्वितः रजनीशकलारम्यो रत्नकुण्डलमण्डितः रत्नसन्मौलिशोभाढ्यो रजन्मञ्जीरभूषणः लोकैकनाथो लोकेशो ललितो लोकनायकः लोकरक्षो लोकशिक्षो लोकलोचनरञ्जितः लोकबन्धुर्लोकदाता लोकत्रयमहाहितः लोकचूडामणिर्लोकवन्द्यो लावण्यविग्रहः लोकाध्यक्षस्तु लीलावते लोकोत्तरगुणान्वितः वरिष्ठो वरदो वैद्यो विशिष्टो विक्रमो विभुः विबुधाग्रचरो वश्यो विकल्पपरिवर्जितः विपाशो विगतातङ्को विचित्राङ्गो विरोचनः विद्याधरो विशुद्धात्मा वेदाङ्गो विबुधप्रियः वचस्करो व्यापकश्च विज्ञानी विनयान्वितः
विद्वत्तमो विरोधिघ्नो वीरो वीगतरागवान् वीतभावो विनीतात्मा वेदगर्भो वसुप्रदः विश्वदीप्तिर्विशालाक्षो विजितात्मा विभावनः वेदवेद्यो विधेयात्मा वीतदोषश्च वेदवित् विश्वकर्माजितभयो वागीशो वासवार्चितः वीरध्वंसो विश्वमूर्तिर्विश्वरूपो वराननः विशाखो विमलो वाग्मी विद्वान् वेदधरो वटुः वीरचूडामणिर्वीरो विद्येशो विबुधाश्रयः विजयी विनयी वेत्ता वरियान् वीरजो वसुः वीरघ्नो विज्वरो वेद्यो वेगवान् वीर्यवान् वशी वरशीलो वरगुणो विशोको वज्रधारकः शरजन्मा शक्तिधरः शत्रुघ्नः शिखिवाहनः श्रीमान् शिष्टः शुचिः शुद्धः शाश्वतः श्रुतिसागरः शरण्यः शुभदः श्रीमान् शिष्टेष्टः शुभलक्षणः शान्तः शूलधरः श्रेष्ठः शुद्धात्मा शङ्करः शिवः क्षितिकण्ठात्मजः शूरः शान्तिदः शोकनाशनः षण्मातुरः षण्मुखश्च षड्गुणैश्वर्यसंयुतः षट्चक्रस्थश्चडूर्मिघ्नः षडङ्गश्रुतिपारगः षड्भावरहितः षट्कः षट्शास्त्रश्रुतिपारगः षड्वर्गदाता षड्ग्रीवः षडरिघ्नः षडाश्रयः षड्किरीटधरः श्रीमान् षडाधारश्च षट्क्रमः षट्कोणमध्यनिलयः षण्ढत्वपरिहारकः सेनानी सुभगस्कन्दः सुरानन्दः सताङ्गतिः सुब्रह्मण्यः सुराध्यक्षः सर्वज्ञः सर्वदः सुखी सुलभः सिद्धिदः सौम्यः सिद्धेशः सिद्धिसाधनः सिद्धार्थः सिद्धसङ्कल्पः सिद्धः साधुः सुरेश्वरः सुभुजः सर्वदृक्साक्षी सुप्रसादः सनातनः सुधापति स्वयं ज्योति स्वयं भूसर्वतो मुखः समर्थः सत्कृतिः सूक्ष्मः सुघोषः सुखदः सुकृत् सुप्रसन्नः सुरश्रेष्ठः सुशीलः सत्त्वसाधकः सम्भाव्यः सुमनः सेव्यः सकलागमपारगः सुव्यक्तः सच्चिदानन्दः सुवीरः सुजनाश्रयः सर्वलक्षणसम्पन्नः सत्यधर्मपरायणः सर्वदेवमयः सत्यः सर्वदा मृष्टान्नदायकः सुयमी सुमनाः सत्यः सर्वविघ्नविनाशनः सर्वदुःखप्रशमनः सुकुमारः सुलोचनः सुग्रीवः सुशिरस्यारः सुराराध्यः सुविक्रमः सुरारिघ्नस्वर्णवर्णः सर्पराजः सदाशुचिः सप्तार्चिर्भूसुरवरः सर्वायुधविशारदः हस्तिचर्माम्बरसुतो हस्तिवाहनसेवितः हस्तचित्तायुधधरो हृताघो हसिताननः हेमभूषो हरिद्वर्णो हृष्टदो हृष्टिवर्धनः हेमाद्रिविद्धं सरूपो हुंकारो हतकिल्बिषः हेमाद्रिजाता तनुजो हरिकेशो हिरण्मयः
हृद्यो हृष्टो हरिसखो हंसो हंसगतिर्हविः हिरण्यवर्णो हितकृत् हर्षदो हेमभूषणः हरप्रियो हितकरो हतपापो हरोद्भवः क्षेमदः क्षेमकृत् क्षेम्यः क्षेत्रज्ञक्षामवर्जितः क्षेत्रपालः क्षमाधारः क्षेमक्षेत्रः क्षमाकरः क्षुद्रघ्नः क्षान्तिदः क्षेमः क्षितभूषः क्षमाश्रयः क्षालिताख क्षितिधरः क्षीणसंरक्षणक्षमः क्षणभङ्गुरसन्नद्धघनशोभिददर्पकः क्षितीन्द्रनाथतनया मुखपङ्कजभास्करः इति नाम्नां सहस्राणि षण्मुखस्य च नारदः यः पठेत् शृणुयाद्वापि भक्तियुक्तेन चेतसा स सद्यो मुच्यते पापैर्मनोवाक्काय सम्भवैः आयुर्वृद्धिकरं पुंसां स्थैर्यवीर्यवर्धनम् वाक्येनैकेन वक्ष्यामि वाञ्छितार्थं प्रयच्छति तस्मात् सर्वात्मना ब्रह्मन् नियमेन जपे सुधी इति श्रीस्कान्दपुराणे ईश्वरप्रोक्ते अगस्त्यनारदसंवादे श्रीसुब्रह्मण्यसहस्रनामस्तोत्रः हरिः ओम्।